छात्री अस्ति वा आम महोदय अस्मि षडो कस्सि प्रदाभ्याम निष्ठातो नः पूर्वस्य छद्रः रदाभ्याम निष्ठातो नः पूर्वस्य च दः रदाभ्याम निष्ठातो नः पूर्वस्य च दः संयोगादेरातो धातोर्यण्यतः संयोगादेरातो धातोर्यण्वतः संयोगादेरातो धातोर्यण्वतः ल्वादिभ्यः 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 ओदितश्च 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 क्षियोदीर्घात् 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 श्योस्पर्शे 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 अञ्चोनपादाने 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 दिवो विजिगीषायां दिवो विजिगीषायां दिवो विजिगीषायां निर्वाणो वाते निर्वाणो वाते निर्वाणो वाते सुशक्कः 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 पचोवः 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 क्षायोमः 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 प्रस्त्योन्यतरस्याम् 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 अनुपसर्गात् फुल्लक्षीबकृशोल्लाघाः अनुपसर्गात् फुल्लक्षीबकृशोल्लाघाः अनुपसर्गात् फुल्लक्षीबकृशोल्लाघाः नुदविदोन्दत्राग्राह्रीभ्योऽन्यतरस्याम् नुदविदोन्दत्राघ्नाह्रीभ्योऽन्यतरस्याम् नुदविदोन्दत्राघ्नाह्रीभ्योऽन्यतरस्याम् नुदविदोन्दत्राघ्राह्रीभ्योऽन्यतरस्याम् नुदविदोन्दत्राघ्राह्रीभ्योऽन्यतरस्याम् नध्याख्या पृ मूर्च्छिमदाम् नध्याख्या प्रमूर्च्छिमदाम् नध्याख्या प्रमूर्च्छिमदाम् वित्तोभोगप्रत्यययोः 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 वित्तं शकलम् भित्तं शकलम् भित्तं शकलम् ऋणमाधमर्ण्ये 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 न सत्तनिषत्तानुत्तप्रतूर्तसूर्तगूर्तानि छन्दसि न सत्तनिषत्तानुत्तप्रतूर्तसूर्तगूर्तानि छन्दसि न सत्तनिषत्तानुत्तप्रतूर्तसूर्तगूर्तानि छन्दसि क्विन् प्रत्ययस्य कुः क्विन् प्रत्ययस्य कुः क्विन् प्रत्ययस्य कुः न शेर्वा न शेर्वा न शेर्वा मोनोधातोः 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 मुवोश्च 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 ससजुषोरुः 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 अवयव अवय सॉरी अवया श्वेत श्वेतवाः पुरोडाश्च अवया श्वेतवाः पुरोडाश्च अवया श्वेतवाः पुरोडाश्च अहन् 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 रोसुपि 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 अम्न अम्नरूधरवरित्युभयथा छन्दसि अम्नरूधरवरित्युभयथा छन्दसि अम्नरूधरवरित्युभयथा छन्दसि भुवश्च महाव्याहृतेः भुवश्च महाव्याहृतेः भुवश्च महाव्याहृतेः वसुस्रंसु ध्वंस्वनडुहान्तः
वसुस्रम सुध्वम स्वनडु हांदः वसुस्रम सुध्वम स्वनडु हांदः तिप्यनस्तेः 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 सिपिधातोरुर्वा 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 दश्च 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 रुवोरुपधाय दीर्घ इकः रुवोरुपधाय दीर्घ इकः रुवोरुपधाय दीर्घ इकः हलि च हलि च हलि च उपधायाञ्च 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 नभर् नभकुर्छुराम् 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 अदसोसेर्दादुदोमः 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 एत ईद् बहुवचने एत ईद् बहुवचने एत ईद् बहुवचने वाक्यस्य टेफ् प्लुत उदात्तः वाक्यस्य टेफ् प्लुत उदात्तः वाक्यस्य टेफ् प्लुत उदात्तः प्रत्यभिवादे अशूत्रे प्रत्यभिवादे शूत्रे प्रत्यभिवादे शूद्रे प्रत्यभिवादे शूद्रे अस्तु अन्यः कोऽपि अस्ति वा एकनिमिषम् सुमति नमस्ते महोदय नमस्ते महोदय श्रूयते वा श्रूयते भवती एकवारम् अनुवदति वा अवश्यम् अवश्यम् श्वः 8.2 एव वा महोदय तत्र श्वः प्रायः कक्षा न भविष्यति यतोहि मम अन्यत् कार्यम् आपतितम् अतः अहं पुनः पाठयामि भवती अनुवदतु अवश्यम् अवश्यम् अवश्यं महोदय षडोः कस्सि षडोः कस्सि षडोः कस्सि रदाभ्यां निष्ठातो नः पूर्वस्य च दः रदाभ्यां निष्ठातो नः पूर्वस्य च दः रदाभ्यां निष्ठातो नः पूर्वस्य च दः संयोगादेरातो धातोर्यण्वतः संयोगादेरातो धातोर्यण्वतः संयोगादेरातो धातोर्यण्वतः ल्वादिभ्यः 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 ओदितश्च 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 क्षियो दीर्घात् क्षियो दीर्घात् क्षियो दीर्घात् क्ष्योस्पर्शे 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 अञ्चोनपादाने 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 दिवो विजिगीषायां दिवो विजिगीषायां दिवो विजिगीषायां निर्वाणो वाते निर्वाणो वाते निर्वाणो वाते सुशक्कः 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 पचोवः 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 क्षायोमः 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 प्रस्त्योन्यतरस्याम् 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 अनुपसर्गात् फुल्लक्षीबकृशोल्लाघाः
अनुपसर्गात् फुल्लक्षीबकृशो लाघाः अनुपसर्गात् फुल्लक्षीबकृशो लाघाः लाघाः नुदविदोन्दत्राघ्राह्रीभ्योऽन्यतरस्याम् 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 नध्याख्यापृमूर्च्छिमदाम् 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 वित्तो भोगप्रत्यययोः वित्तो भोगप्रत्यययोः वित्तो भोगप्रत्यययोः वित्तं शकलम् भित्तं शकलम् भित्तं शकलम् ऋणमाधमर्ण्ये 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 न सत्तनिषत्तानुत्तप्रतूर्तसूर्तगूर्तानि छन्दसि न सत्तनिषत्तानुत्तप्रतूर्तसूर्तगूर्तानि छन्दसि न सत्तनिषत्तानुत्तप्रतूर्तसूर्तगूर्तानि छन्दसि क्विन् प्रत्ययस्य कुः क्विन् प्रत्ययस्य कुः क्विन् प्रत्ययस्य कुः न शेर्वा न शेर्वा न शेर्वा मोनो धातोः मोनो धातोः मोनो धातोः मोश्च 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 ससजुषोरुः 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 अवया श्वेतवाः पुरोडाश्च अवया श्वेतवाः पुरोडाश्च अवया श्वेतवाः पुरोडाश्च अहन् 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 रोसुपि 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 अम्न रुधरचरित्युभयथा छन्दसि अम्नरुधरवरित्युभयथा छन्दसि अम्नरुधरवरित्युभयथा छन्दसि भुवश्च महाव्याहृतेः श्रुतं भुवश्च महाव्याहृते भुवश्च महाव्याहृते वसुस्रंसु ध्वं स्वनडुहान्तः वसुस्रंसु ध्वं स्वनडुहान्तः तिप्यनस्तेः तिप्यनस्तेः मम पुस्तके तेः नास्ति ते एव अस्ति तिप्यनस्तेः सिपिधातोरुर्वा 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 दश्च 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 रुवोरुपधाय दीर्घ इकः व्रोरुपधाय दीर्घ इकः व्रोरुपधाय दीर्घ इकः अलि च हलिक हलिच उपधायां च नाभकुर्च्छुराम् उपधायां च नभकुर्च्छुराम् नभकुर्च्छुराम् अदसोसेर्दार्दुदोमः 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 एत ईद् बहुवचने
एतईद बहुवचने, एतईद बहुवचने। धन्यवाद सुमति भगिनी। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महीषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं, लोकाः समस्ताः सुखिनो भवन्तु।